संस्कृतमिति नामिकायाः संस्कृतसम्बद्धसंस्थायाः हीरकमहोत्सवे अन्तर्जालमाध्यमेन सञ्चालितायां संस्कृतसम्भाषणस्पर्धायां प्रतियोगिरूपेण समुपस्थितः अस्मि। चित्तवनमण्डलतः अहं दिग्विजय लामिछाने नामकः महिषसंस्कृतगुरुकुलस्य छात्रः। अस्तु तावत् सर्वप्रथमं कोरोना महामारी प्रभाविते विश्वस्मिन् सर्वेभ्यः जनेभ्यः आरोग्यतां कामये। ततश्च अस्याः सम्भाषणस्पर्धायाः समायोजकाय आराणशासनम् अद्यपर्यन्तं सुदीर्घकालतः राजनीतिक्षेत्रे सामाजिकक्षेत्रे विशेषतः पौरस्त्यवाङ्मयस्य सनातनसंस्कृतेश्च संरक्षणाय च दत्तयोगदानाय जयतु संस्कृतिमिति संस्थानाय कोटिशः हार्दापणं समर्पयामि। अहमद्य अस्मिन् चलच्चित्रखण्डे मम देशः मम गौरवमिति शीर्षके स्वकीयां वक्तृत्वप्रतिभां प्रस्तौमि। मम स्वराज्य गौरवगानं प्रत्येकं नेपालीभिः श्रवणीयं भवेत् इति मम विश्वासः अस्ति। स्वकीय जन्मभूमिः यस्य कस्यचिदपि कृते गौरवभूमिः वर्तते। यदि स्वराज्यं विहाय अन्यं राज्यं गौरवत्वं स्वीकरोति तर्हि तु जन्मभूमिः दुःखः भवति। यदा इंग्लैंड देशस्थानां गौरवभूमिः इंग्लैंड देशः, तथैव जापान अमेरिका भारतस्थानां जनानां गौरवभूमिः तेषां जन्मभूमिः एव। मम जन्मभूमि नेपालः, मम गौरवभूमि नेपालः। मम स्वदेशाभिमानः अन्येषामिव मम एव श्रेष्ठः इति भ्रमधारपटने नास्ति। लक्षणप्रमाणाभ्यां वस्तुसिद्धिः न तु प्रतिज्ञामात्रेण इति वचनवत् मम स्वदेशाभिमाने सन्ति लक्षणप्रमाणानि। मम तु चिरकालसम्पुष्ट संस्कृति सभ्यता सदाचारादि सम्पत्सम्भाधारे परिपोषितः स्वदेशाभिमानः वर्तते। विश्वस्मिन् सर्वेपि जनाः स्वकीयं राज्यम् अन्येभ्यः सर्वेभ्यः देशेभ्यः पृथग्रीत्या परिचाययन्ति। चीनदेशस्थाः साम्यवादजनकत्वेन स्वराज्यं परिचाययन्ति। इराकदेशस्थाश्च भूतैलोत्पादने सर्वश्रेष्ठत्वेन स्वराज्यं परिचाययन्ति। परन्तु यदि कश्चन वैदेशिकजनः तव देशस्य परिचयः कः इति पृच्छति तर्हि अहं स्वकीयं देशस्य परिचयं नैकेन प्रकारेण अपि तु सहस्रप्रकारेण सहस्ररीत्या प्रस्तोतुं शक्नोमि। मम देशः नेपालितनेपालः। मम देशः सन्तत सनातन सभ्यता संरक्षण सन्धूयमान ध्वजवाहकः। मम देशः अनाथनाथ पशुपतिनाथ सनातीत नगरः। मम देशः विश्वकिरीटीभूत मृडाल गौरशृङ्खला राज सगरमाथा शेखरः। मम देशः जीवजगद्यत्री गौतम बुद्धजनकः। मम देशः स्वकीयाद्भुत प्राकृत सौन्दर्य पराजिता त्रिविष्टपवैभवः। अस्माकमेव हिमगिरिगुहायां श्वेतवराहकल्पे वैवस्वतमनुः नौकां सप्तर्षिभिः सह आनिनाय अस्मिन् देवदेशे मानव सभ्यता विकासस्य ब्रह्ममुहूर्तः जातः इति पुरातनजीवास्मा वैज्ञानिकाः तर्कन्ते। वेदस्थ उद्घोषयति यत् उपौहरे गिरीणां संगमे च नदीनां धिया विप्रो अजायत। अत्रैव प्रातविधिः पदस्य जनकस्य अष्टावक्रेण सह ब्रह्मसंवादः। अत्रैव भगवान् गौतम बुद्धः शिष्यान् उपदिदेश यत् न हि वेरेण वेराणि सम्मन्तीर कुदाचन अवेरेण च सम्मन्ति एष धम्मो सनातनो। इयमेव भूमिः वाल्मीकि व्यास पुलः कौशिक कपिलादीनां कैवल्यपथ प्रदर्शकानां मन्त्रद्रष्टानां तपोभूमिः। अत्रैव पाणिनिः अष्टाध्यायीं रचयामास। मम देशस्यैव निर्मल जल जङ्गल सौन्दर्येण तुष्टः तत्र भगवान् श्रीहरिः गृहीतपाषाढविग्रहः शालग्राम रूपेण गण्डकी गर्भे अवततार। तथैव अनवरत पतनरत तुषार तोषितः भगवान् आशुतोषः किरातेश्वर रूपेण नवीनां सभ्यताम् अत्रैव प्रणिनाय। अस्ति अन्यः कश्चित् एतादृशः देशः जगति तले। मम देशे एव धर्मपापयोः विरोधः धर्मधर्मयोः अविरोधः। मम देशे धार्मिकसंहिता तु अस्त्येव अपि तु प्राकृतिकसंहिता अपि अस्ति। यत्र तुषारपातेन कम्बलबन्धुविजनाः कम्पमानाः भवन्ति तस्मादेव नातिदूरे पर्वतप्रदेशे ग्रामबालकाः तडागनद्यादीनां शीतजले उत्प्लवमानाः दृश्यन्ते। पुनः तस्माच्च नातिदूरे तराईप्रदेशे धर्मतापतप्ताः त्यक्तवस्त्रसञ्जालाः कौपीनमात्रैकधारिणः जनाः वटपिप्पलादिवृक्षमूले शयानाः दृश्यन्ते। मम देशे विंशत्युत्तरैकशताधिकाः मौलिकपरम्पराः मौलिकभाषाः जातिविशेषाः सन्ति। लम्बनासिकाः ब्राह्मणक्षत्रियादयः, स्थूलनासिकाः शेर्पा गुरुयादयः, कृष्णवर्णः यादवादयः, श्वेतवर्णः मगरादयश्च सर्वेऽपि रङ्गाः इन्द्रधनुषमिव नेपालदेशं शोभयन्ति। परन्तु अधुना देशस्य सञ्चालकाः उपरिस्थाः जनाः मणिं विहाय काचमिच्छन्तः सन्तः। देशस्य सभ्यतां संस्कृतिम् आदर्शं च विस्मृत्य परकीय संस्कृतेः परकीय दर्शनस्य विकासाय तत्पराः सन्तः स्वधर्मपुराणे एव निमग्नाः सन्ति। तत्तु वानरस्य हस्ते नारिकेलमिति उक्तिरिव वर्तते। तथापि अस्माकं देशः भविष्ये भूतकालिकं स्वर्णकालं पुनः प्रत्यावर्तते इति अहं विश्वसिमि। मम देशः भौगोलिकदृष्ट्या सङ्कुचितोऽपि स्वकीय मौलिकपरम्परया विस्तारितः द्रव्यादिवैभवे निर्धनोऽपि साहस धैर्य स्वाभिमानादिधनेन विश्वसमक्षे सम्भ्रान्तः यत्र जनिं लब्ध कश्चन मूर्ख एव पश्चात्तपते। अहं तु एतादृशस्य स्वर्गविशिष्टस्य देशस्य नागरिको भूत्वा स्वाभिमानं वदामि अहं नेपाली अस्मि।
किमधिकम् अपर्याप्तं मम वचनं मम देशस्य गौरवगाने। यथा महाकवि कालिदासः शकुन्तलायाः सौन्दर्यं वर्णयति तथैव मम देशः अनाघ्रातं पुष्पं किसलयमधुनं कररुहै अनाविद्धं रत्नं मधुनवमना स्वादितरसम् अखण्डं पुण्यानां फलमिव तद्रूपमनघं न जाने भोक्तारं किमिह समुपस्थासिति विधि। जयतु संस्कृतं जयतु नेपाल जननी। जननी जन्मभूमि स्वर्गादपि गरीयसी। सभाध्यक्ष महोदयाः, प्रमुखातिथयः, विशिष्टातिथयः, अतिथयः, निर्णायक गुरवः, मम प्रतियोगिन सखाय अन्य सर्वदयास। जयतु संस्कृतम् इयं संस्था संस्कृतोपकाराय बहुधा शोभनं कार्यं सम्पादयन्ती वर्तते। तया युतेस्मिन् वक्तृत्वे श्री परमानन्द संस्कृत गुरुकुलं विद्यापीठस्य सन्तोष पश्याल। मम देशः मम गौरवम् इति विषये स्वयं वक्तृत्वं प्रस्तौमि। मम देशः मम गौरवम्। मम देशः मम गौरवम् अस्ति। मम देशः नेपालः मुख्यतया पौरस्य दर्शन माध्यमेन अर्थात् सांस्कृतिक रूपेण, आध्यात्मिक रूपेण, भौगोलिक रूपेण, प्राकृतिक रूपेण, सामाजिक रूपेण च मम गौरवस्य कारणतां भजते। देवदेश हिमालय देश इति नामद्वयं प्रायः सशब्दं मम देशाय प्रयुज्यते। तपपूतानां त्रिकालदर्शिनां मुनीनां तपोजन्यम् अलौकिकं चिन्तनं वहन्तीनां हिमनदीनां निष्किञ्चन जलद्वारा यथाक्रमम् अनुसिक्तानां हिमाल पहाड तराई प्रदेशस्थानां दिव्यौषधीनां प्रभावेण अहर्निशां स्वस्थायमानानां मानवानां अपि तु समेषामपि प्राणिनां परम पवित्रं चिन्तनम् इत एव समग्रं विश्वं प्राप्नोति इति महान् प्रमोदः। उक्तञ्च एतद् देश प्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवः। हिमालयः तथा पवित्र नदी संगमः ज्ञानस्य आविर्भावाय कल्प्यते इति तु सिद्धान्तः। ॐ उपह्वरे गिरीणां संगमे च नदीनां धिया विप्रो अजायत इति मन्त्रवर्णात्। अतएव मुनिवर पाणिनि अत्रैव तपस्या महेश्वर प्रसादेन लौकिक वैदिको भय साधारण शब्दानुशासकम् अनुपमम् अभूतपूर्वम् अभावी च शास्त्रं निर्ममे। व्यासदेव अत्रैव स्थित्वा पुराणादीनां ब्रह्मसूत्रादीनां च निर्माणं चक्रे। एवं पराशर जैमिनि कपिल प्रभृतयो महामुनयः कर्कशतर तपोद्वारा लब्धालोकेन इमं देशं चकासिरे। एवं भगवती सीता शान्तिदूतो गौतम बुद्ध इति सर्वे अपि देशं गौरवत्वम् आदरति। अनेक सांस्कृतिक पद्धतयः परम्पराभ्याम् अत्र गौरवकारणानि। किं बहुना अत्र तु रोदिगृहे गीयमानानि न कालिदास शेक्सपियरादीनां कविभ्यो न्यूनायन्ते, परन्तु अधुना पाश्चात्य संस्कृतेः अत्यन्त प्रकोपवशात् स्वकीयामुच्चैः शोभमानां परम्परां हित्वा पाश्चात्य संस्कृति मङ्कुरतां तु स्वगृहे पायसं त्यक्त्वा भिक्षाम् अटति दुर्मति इति स्थितिः। अत्र प्राकृतिक सुन्दरता, भौगोलिक परिपूर्णता च अवर्णनीया। एकत्रैव देशे सर्वत्र विश्वस्मिन् उपलभ्यमानं वातावरणम् अत्र लभ्यते। हिमालयस्य मधुरं स्वास्थ्यं, पर्वतानां हरितायमानत्वं, विविधौषधधारकत्वं, तराई प्रदेशस्य सर्वान्नदायकत्वं च कस्य मन सभाध्यक्ष महोदय च कस्य मन गौरवाय न नयेत्। हिमालय रूपं मञ्जुषिरः उच्चीकृत्वा पर्वतेषु श्वेत रक्त पित्त हरितादि पुष्पाणां देशिकं पटं धारयन् तराई प्रदेशस्य सकल लाभद्वारा मम देशे विश्वस्मिन् अग्रेसरतां प्राप्नोति इति मम देशः मम गौरवं वर्तते। एतावत्सु सर्वेषु स्वत्सपि अधुना राजनैतिक स्थिरतायाः पृथ्वीनारायण भीमसेनादि पालितोऽयं देशः सांस्कृतिकीं राजनीतिकीं च निष्ठां हित्वा अन्धेनैव नियमाना यथान्धाः इति वदन्धने तृत्वकारणेन सङ्कटपथम् आरोहति। कदाचित् चिन्तापि वर्तते मयि तथा पशुपतेः गौतम बुद्धस्य च कृपा अत्रैव सर्वदा राजते इति स्मारं पुनः गौरवत्वं न जाहाति। वैदेशिका अपि अस्माकं देशस्य गौरवं मुक्तकण्ठेन गायन्ति। यथा अभिदास I may have been born in another place, but I feel I am from Nepal. The magic of Nepal has to be felt. अन्त्यस्य स्वरचितेन एकेन पदेन स्वदेश गौरवं गायन् प्रतिपादयन् स्वीयां वक्तृतां समापयामि। सम्भुर्देशो हिमगिरिला कान्तिभिः शुभ्यमान गौरी सीता पवित्र शरणे क्रीड्यमानो विशेष शान्तेः धारा प्रवहति शनै बुद्ध ज्ञानोदयेन शान्तो दिव्यो मुनिगणयुत किन्न भो गौरवेण
शान्तो जीव्यो मुनिगणयुत किन्न भो गौरवेण। शब्दलालित्यलीलावनं संस्कृतं चारुमाधुर्यधारागृहं संस्कृतं विश्वचेतस्समत्कारकं संस्कृतं पूर्वजानां यशः स्मारकं संस्कृतम्। एतां सभामधिकुर्वन्तः सभाध्यक्षमहाभागाः, सभाभूषणाः, प्रमुखातिथयः, विशिष्टातिथयः, अन्ये अतिथयः, पण्डावन्तो निर्णायकगुरवः, सर्वेण्ये पूज्याः मातृपितृगणाः, भ्रातृगणाश्च। श्री परमानंद संस्कृत गुरुकुले अधीयानः कुशल भट्टराय नामाहमद्य संस्कृतं लोकभाषा भवेत् इति विषये स्वकीयां वक्तृतां प्रस्तोतुमिहे। सभापति महोदयाः संस्कृतभाषा साकल्येन परिपूर्णा परिष्कृता पूर्णतो वैज्ञानिकी सर्वोपकारिणी भाषा वर्तते इति वयं शृणुमः बारम्बारम्। अन्याः भाषाः अस्याः भाषायाः एव परिमाणरूपाः इत्यपि प्रमाणितं वैज्ञानिकैः। लौकिक वैदिको भय साधारण सकल शब्द प्रकाशिका इयं भाषा दैवी भाषा इति मन्यते। अतः अमर भाषा, गिर्वाण, भारती इत्यादि संज्ञां लभते इयं भाषा। अस्यां च भाषायाम् उपनिषत्सु, वैद्यग्रन्थेषु, दर्शनक्षेत्रे, न्याय व्याकरणादि ग्रन्थेषु च क्षिप्तं रहस्यं केषाञ्चिदेव प्रकाशितम् इत्यत्रापि न संस्थितिः। वसुधैव कुटुम्बकम् एकं सद्विप्राः बहुधा वदन्ति विश्वस्त्वा सर्वा वाञ्छन्तु मातुद्राष्ट्रमधिभ्रषद। प्रथमो दैव्यभिषक मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे। सतञ्जीवेद शरदः विश्वतश्चक्षुरुत विश्वतोमुख इत्यादि ज्ञान विज्ञान धाराणाम् अजस्र प्रवाहः भाषाम् एनां भूषयति। अस्यां च स्थितौ संस्कृतभाषायाः लोकभाषात्वम् उचितं सत्स्यत्येव। लोकभाषा नाम लोकैः सर्वैरपि जनैः व्यवहारादिषु भाष्यते यासा इति। लोकः यदा एनां भाषां प्रयुञ्जते तदा एषा लोकभाषा भवतीति। यथा अधुना नेपाली भाषा लोकभाषा तद्वत्। यद्यपि लोकशब्देन सर्वाः प्रजाः गृह्यन्ते तथाप्यत्र तद्देशीय लोकानां भाषात्वे तात्पर्यं भाति। क्रमशः सर्वलोकस्यापि भवेदिति। सभापति महोदयाः विचार्यमाणे सति अस्याः लोकभाषात्वे औचित्यं दृश्यते एव। आध्यात्मिकदृशा, सांस्कृतिकदृशा, परम्परादृशा, समाजदृशा च एषा लोकभाषा भवितुमर्हति। प्रथमं तावद् संस्कृतभाषायाः उच्चारणं यदि नियमेन स्यात् तदा तद्वारा एव अनेकासां शारीरिकमानसिकसमस्यानां निराकरणं भवति। शुद्धोच्चारणे सति शरीरस्थसूक्ष्मतन्त्रीणां कम्पनेन तन्त्र्यः सक्रियाः भवन्ति। सर्वत्र देहे ऊर्जा प्रवाहः भवति। तथैव मनसि स्थितानां दुर्विचाराणां व्यूहो अपि तेन ऊर्जा प्रवाहेण विहन्यते। सांस्कृतिकदृशापि विशेषतो नेपाले संस्कृतभाषा लोकभाषा स्यात्। पौरस्त्यसभ्यतायाः उद्गमभूमिरियं संस्कृतभाषायाः मूलक्षेत्रम् आदिक्षेत्रमिदम्। अत्रत्याः सर्वाः संस्कृतयः विषेकादि श्मशानान्ताः संस्कृतसम्मताः। तर्हि अजानतोऽपि इयं भाषा लोकभाषा तु अस्त्येव। औपचारिकशास्त्रीयकार्येषु गत्यन्तराभावात् अतः लोकैरप्यं यदि प्रयुज्येत तद् अतीव साधु। सामाजिकदृशा, नैतिकदृशा च इयं लोकभाषा भवितुमर्हति। अस्याः तत्त्वानां परिशीलनेन लोकः यदि नीतिशालिनः स्युः, आत्मनः प्रतिकूलानि परेषां न समाचरेत्, हरणं च परस्वानां परदाराभिमर्शनं यत्कर्म कुर्वतोस्य स्यात् परितोषोऽन्तरात्मनः तत्प्रयत्नेन कुर्वीत विपरीतं तु वर्जयेत्। मातृदेवो भव, पितृदेवो भव, सत्यान्न प्रमुदितव्यं यथात्मनि तथा परे इत्यादि तत्त्वानां परिशीलने समाजकल्याणाय अस्याः लोकभाषात्वम् उचितम्। सभापति महोदयाः राजनैतिकदृशापि अस्याः लोकभाषात्वे अनया परिष्कृताः शासकाः यदि स्युः तदा लाभः। यद्यपि भाषायाः एव माध्यमेन न लाभः चारित्रिकपतने सति तथापि एषा जननी स्वकीयान् सेवकान् सर्वतोभावेन रक्षति इति मे दृढविश्वासः। अतः चरित्रनिर्माणद्वारा समाजनिर्माणे, राष्ट्रनिर्माणे च इयम् उपयोगिनी। इत्थं च आध्यात्मिक, सांस्कृतिक, पारम्परिक, नैतिक, सामाजिक, वैज्ञानिकदृशापि एतस्याः लोकभाषात्वम् उचितम्। वस्तुतस्तु प्राचीनकाले इयमेव लोकभाषा आसीत्। वर्तमानेपि बहुभिः जनैः प्रयुज्यते इति लोकभाषा वर्तते। अन्ते च इयमेव सर्वोपकारिणी भविष्यति इति इयं लोकभाषा तु अस्त्येव। अतः भवेत् इत्युक्तिरसङ्गता। आदावन्ते चेद् ह्यस्ति वर्तमानेपि तत्तथा इति। आदावन्ते चेन्नास्ति वर्तमानेपि तत्तथा इति वचनस्य तात्पर्यं भवत्येव। तथापि सामान्यजनैः अस्याः लाभः प्राप्तव्यः इति सर्वैरपि लोकैः भाष्यमाणा सति इयं लोकभाषात्वं लभेत इत्युक्तिः सफला।
अन्ते चास्याः लोकभाषात्वं साधयितुम् अहं भवन्तश्च भूरिशः प्रेताः भवेम इति ब्रुवन् सर्वान् प्रणत्य विरमामि। ओम अस्तु। जयतु संस्कृतं, जयतु संस्कृतं, जयतु संस्कृतम्। जानाति विविधः भाषा, जानाति विविधः कलाः, आत्मानं नैव जानाति यो न जानाति संस्कृतम्। अस्याः सभायाः सभापत्यमलङ्कुर्वाणाः श्रेयांसः सभापतिमहाभागाः, सभायाः शोभां वर्धयन्तः श्रेयांसः अतिथिवर्याः, अन्ये विद्वद्वरेण्याः गुरुवर्याः, विजयमालामभिलषन्तः प्रतिस्पर्धिनः सखायः। अहम् अञ्जनलुङ्गेलः श्रीनिपाल वेदविद्याश्रमस्य छात्रः। अद्य जयतु संस्कृतम् इति संस्थायाः समायोजितायां वक्तृत्वस्पर्धायां विश्वविद्यालयस्य प्रतिनिधित्वं कुर्वन् प्रसिद्धामि तमाम्। इदानीन्तनः केचित् आत्मानम् आधुनिकं मन्यमानः जनः संस्कृतशिक्षां प्राक्तनीम् अद्यत्वे अनुपयोगिनीं च साधयितुं मुदितः दृश्यन्ते। तेन अद्य अहं संस्कृतशिक्षायाः महत्त्वम् इति विषये स्वकीयान् विचारान् प्रस्तौमि। सभ्याः समूपसरपूर्वकात् धातोः पदप्रत्यये सति निष्पन्नस्य संस्कृतशब्दस्यार्थः कृतसंस्कारत्वेन दोषरहितम् इति भवति। तेन संस्कृतं खलु दोषरहितं परिष्कृतम् अनेकविधज्ञानराशिसमृद्धं च भाषारत्नं वर्तते। मान्याः अद्यत्वे सद्व्यवहार शिक्षणाय, संस्कारस्य पालनाय, शिक्षाक्षेत्रस्य विकासाय, सच्चरित्रवतो नागरिकस्य उत्पादनाय च संस्कृतशिक्षा महत्त्वपूर्णा वर्तते। एतावदेव न समाजे शान्तेः सुव्यवस्थायाश्च स्थापनाय, पौरस्त्यज्ञानराशिः अर्जनाय एवं अन्तरिक्षादिषु अनुसन्धानाय च संस्कृतशिक्षा परमावश्यकी वर्तते। अद्यत्वे समाजे भ्रष्टाचारः, महिलानाम् उत्पीडनं, यूनां दुर्व्यसनग्रस्तता, प्रतिजनं प्रतिक्षणम् अवसादः इत्याद्याः नैकविधाः समस्याः दरीदृश्यन्ते। अद्यत्वे पारिवारिकानां सदस्यानां परस्परं सद्भावो न दृश्यते। अद्य अनुजः अग्रजं हतवान्, भगिनी भ्रातृभिः बलात्कृता बभूव, पुत्रा मातापितॄणां विश्वासघातम् अकुर्वन् इत्यादयः दुराचाराः प्रतिदिनं पत्रिकादिषु पठ्यन्ते, आकाशवाण्यादिषु श्रूयन्ते, दूरदर्शनेषु दृश्यन्ते च। अत्र प्रश्नः जागर्ति, अस्याः समस्यायाः समाधानं कः करोति? तस्य उत्तरमस्ति केवलं संस्कृतस्य नीतिमूला शिक्षा एव। यदा संस्कृतस्य सत्यं वदः, धर्मं चरः, अहिंसा परमो धर्म, मातृवत्पदारेषु इत्याद्याभिः अनुशासनशिक्षाभिः यदा जनाः शिक्षिताः भवन्ति तदा एव समाजः परिष्कृतः विकसितः भवितुं शक्नोति इति दृढीयान् विश्वासः। अद्यत्वे समाजस्य एका महती समस्या वर्तते, पतिपत्न्योः सम्बन्धविच्छेदः, विवाह मासानन्तरं सम्बन्धविच्छेदः, पुनर्विवाह पुनः सम्बन्धविच्छेदः। एतादृशी आधुनिकी प्रवृत्ति अविच्छिन्नां कुलपरम्परां पारिवारिकपर्यावरणं दूषयति। वस्तुतस्तु पतिपत्न्योः परस्परम् आजीवन सम्बन्ध संस्थापनार्थमपि संस्कृतशिक्षा अपरिहार्या वर्तते। यतोहि मम प्रतीति हृदयं ददामि, मम चित्तम् अनुचितम् अस्तु। एतादृशी समर्पणभाव शिक्षिका संस्कृतशिक्षा एव सामाजिकं जीवनम् आदर्शमयं सुखमयं निर्मातुं शक्नोति। अद्यत्वे समाजे शिक्षितं मन्याः जनाः नैतिकताविहीनाः विनयशून्याश्च दृश्यन्ते। प्रतिवर्षं शिक्षाक्षेत्रे अधिकाधिको धनराशि व्ययी भवति, तथापि किमर्थं शिक्षानीतिः सदा सर्वदा असफला असमर्था च वर्तते? एतस्य कारणं किम्? एतस्य कारणं वर्तते संस्कृतशिक्षारहिता आधुनिकी शिक्षानीतिः। यावत् कालपर्यन्तं कोऽपि शिक्षकः स्वाध्यायान् प्रमोदः, स्वाध्याय प्रमोदनाभ्यां न प्रमोदितव्यं, तद्धितवः इति व्यावहारिकरूपेण शिक्षयितुं न शक्नोति, तावत् कालपर्यन्तं शिक्षाक्षेत्रे कथमपि विकासः न सम्भवति। हे सम्मान्यः संस्कृतानुरागिणः, अस्माकं संस्कृतवाङ्मये प्रतिपदम् अनुशासन शिक्षा, सदाचार शिक्षा वर्तते। इयं संस्कृतभाषा नित्या नियमेन परिपूर्णा अस्ति। प्राचीनानां ऋषीणां महर्षीणां कवीनां तत्त्वज्ञानम् अनवरतश्रमस्यैव फलं यत् ईदृशं सदाचारेण परिपूर्णं, नित्याभरितं, नियमेन विलसितम्, अनुशासनेन च समन्वितं संस्कृतवाङ्मयम् अस्माकं सविधिः वर्तते। परन्तु अद्यत्वे ऋषीणां तपसा पूतेऽस्मिन् भारतवर्षे एव संस्कृतस्य अध्ययनपरम्परा प्रतिदिनं न्यूनायमाना दृश्यते इति खेदस्य विषयः। अद्य अत्रत्या शिक्षानीति विदेशस्य अन्धानुकरणेन चलति, परन्तु पाश्चात्याः संस्कृतवाङ्मयस्य अध्ययने प्रतिदिनं जागरूका दत्तचित्ताः दृश्यन्ते। किं भवन्तः जानन्ति? जर्मनी देशस्य 14 विश्वविद्यालयेषु संस्कृतभाषा पाठ्यते। संसारे अनेकेषु विश्वविद्यालयेषु संस्कृतम् अध्याप्यते, परन्तु वयं स्वनाभिः सर्वम् अजानन्तो मृगा इव दिग्भ्रान्तः स्मः। वयं पूर्वजेभ्यो अविच्छिन्नतया अस्मागच्छन्तीम् इमां संस्कृतधाराम्, इमां ज्ञानं वयं यदि स्वसन्ततिभ्यो दातुं न शक्नुमश्चेत्
अस्माकं सन्ततयः अस्मान् धिक्करिष्यन्ति तादृशं समयं न आगच्छेत् यदा अस्माकं सन्ततयः अस्माकं पौत्रादयः पाश्चात्यानां पार्श्वे गत्वा मह्यं संस्कृतस्य ज्ञानं ददातु मह्यं वेदस्य ज्ञानं ददातु इति रुदन्तः रिक्ताञ्जलिं प्रसारयुः एतावता सद्व्यवहारस्य शिक्षणाय संस्कारस्य पालनाय शिक्षा क्षेत्रस्य विकासाय सच्चरित्रवतो नागरिकस्य उत्पादनाय च संस्कृतशिक्षा अपरिहार्या वर्तते अन्ते गृहे गृहे संस्कृतगर्जनं स्यात् मुखे मुखे संस्कृतनर्तनं स्यात् बालोऽपि ब्रूयात् तरुणोऽपि ब्रूयात् वृद्धोऽपि ब्रूयात् ननु विश्वभाषाम् इत्येव उक्त्वा स्वकीयान् विचारान् अत्रैव उपसंहरामि ओम अस्तु जयतु संस्कृतम्। समादरणीयः जयतु संस्कृतमिति संस्थायाः अध्यक्ष महोदयाः अन्ये पदाधिकारिणः एतस्याः प्रतियोगितायाः निर्णायकवर्ग अन्ये समादरणीयः महानुभावाः अहमस्मि प्रभात रिजालः वर्दिया जनपदाभिजनः अत्र हम जयतु संस्कृतम् इत्याख्या संस्थया समायोजिते वक्तृत्वकला प्रदर्शन कार्यक्रमे स्वतन्त्ररूपेण सहभागी अस्मि। अत्र हम श्रव्य दृश्य प्रविधि माध्यमेन संस्कृतं लोकभाषा भवेत् इति विषये स्वकीयं वक्तृत्वं प्रस्तुवन् अस्मि। प्रकृतशीर्षके त्रीणि पदानि सन्ति तेषु सर्वप्रथमं संस्कृतम् इति पदं समुपसर्गपूर्वकात् क्री धातोः कत प्रत्ययः इति निष्पद्यते। संस्कृत शब्दस्य अर्थः भवति परिष्कृतम् अलङ्कृतं भूषितम् इति। पुनश्च तत्पदं शास्त्रीयाम् अत्यन्त समृद्धां व्याकरण संबंधी दोषरहितां संस्कृत भाषात्र बोधयति। अत्र प्रयुक्तः संस्कृत शब्दः संस्कृत भाषायाः द्योतकः इत्याशयः। लोकभाषा भवेत् इति वाक्यद्वारा संस्कृत भाषा जनव्यवहारोपयोगित्वं स्यात् इति इच्छा अभिव्यज्यते। संस्कृतं लोकभाषा भवेत् इति कथनं तदानीम् एव सङ्गतं भवेत् यथा संस्कृतभाषायाः महत्त्वं सर्वैः ज्ञायते अतः सर्वप्रथमं तदुच्यते। जानन्त्येव समये भाषाशास्त्रिणः यः जगति विद्यमानासु भाषासु संस्कृतभाषा सर्वश्रेष्ठा सर्वोत्तमसाहित्यसंयुक्ता प्राचीनतमासीति। भारतीयसंस्कृतिर्मूलभूताः वेदाः स्मृतयः पुराणानि दर्शनानि इत्येवं सकलमपि संस्कृतभाषायाः विवर्तरूपमेव। तथैव इदमपि अनितर साधारणं वैशिष्ट्यं भवति यत् अस्यां भाषाम् एकैकोऽपि शब्दः प्रकृतिप्रत्ययविभागादि संस्कारेण व्युत्पादितो वर्तते। एवमेव अस्याः भाषायाः एकैकोऽपि वर्णः कस्मिन् स्थाने उत्पद्यते कस्य वर्णस्य कः प्रयत्नः इत्यादि विचाराः बहुधा प्रतिपादिताः। अकुह विसर्जनीयानं कण्ठः पृष्ठं प्रयत्नं स्पर्शानाम् इत्यादि वचनैः भगवता पाणिनिना वर्णानां स्थानप्रयत्नादिभिर्विवेचिताः। अन्य संस्कृत भाषायाः महत्त्वपूर्णा विशेषता अस्ति यत् एषा भाषा अविकृता सततम् एकरूपेणैव विद्यमाना शाश्वती भाषा अस्ति। अस्माकं पूर्वजैः येन रूपेण एषां शब्दानां प्रयोगः यथा कृतः तथैव अधुनापि तेषां शब्दानां प्रयोगः तथैव जातोऽस्ति न खल्वन्य भाषा एतादृशी। अतः एकवारं संस्कृतभाषायां ज्ञानं सम्यक् जायते चेत् सदा संस्कृतज्ञानं जायते। एतस्मात् कारणात् एव संस्कृतभाषा न केवलं सर्वेषामपि ग्रन्थानाम् अपितु समस्तस्यैव वाङ्मयस्य लोकप्रियता अद्यावधि वर्तते। परन्तु अन्याः भाषास्तु प्रतिदिनं परिवर्तिताः भवन्ति। स्वल्पवर्षेभ्यः पूर्वं लिखितः शब्दः स्वल्पवर्षात् पश्चात् न बुध्यते। अतः संस्कृतभाषा लोकभाषा भवितुं शक्नोति इति सम्भावना सर्वाधिका वर्तते। तथैव वाचकसङ्गणकस्य कृते सर्वाधिक्येन उपयुक्ता भाषा इयमेव। अपि चात्र समासादिना बहुनां पदानां मेलनेन धातोः कृत्प्रत्ययस्य प्रातिपदिकस्य तद्धितानां च मेलनेन नवानां शब्दानां निष्पादनं कर्तुं शक्यते इत्यतः संस्कृतभाषा विस्तृता भाषा वर्तते। तथैव नेपाली हिन्दी प्रभृतीनां बह्वीनाम् आर्यभाषाणाम् अपि जननी भाषापि इत्येव। अस्माकं संस्कृतिः अस्माकं संस्कारः अस्यामेव भाषायां निहितेति अस्माकं संस्कारभाषा वर्तते। एषा भाषा भारतवर्षस्य प्राणभूता भाषा वर्तते। एषा भाषा भारतवर्षम् एकस्मिन् सूत्रे निबध्नाति। एषा भाषा प्रतिदिनं विविध संस्कारकार्येषु प्रयुज्यते। एषा च भाषा न केवलं भाषारूपेणैव अस्माकं पूर्वजैः व्यवहृता अपितु संस्काररूपेण नीतिरूपेण आचाररूपेण च परम्परिता। देवपितृकार्येषु सङ्कल्पवाक्यानि कथितानि दृश्यन्ते इति एतस्य प्रमाणं। नीतिशिक्षाचार व्याख्यान परम्परा संस्कृतभाषाश्लोकेनैव परम्परिता इति अन्यत् प्रमाणम्। इयं चैतादृशी अनितर साधारणगुणविशिष्टा इयं भाषा लोकभाषा भवेदेव। परन्तु मनोमे खिद्यते इदानीं यतः केचिदेव जनाः संस्कृते व्यवहरन्ति आङ्ग्लभाषा व्यामोहेन अम्बेति शब्दं परित्यज्य मातेति शब्दं परित्यज्य मृतकार्थ प्रातिपदिकेन मम्मी इति अपशब्देन व्यवहरन्ति। परन्तु पुराकाले सामान्योपि जनः संस्कृतभाषां जानाति स्म। तत्रिका प्रचलिता कथा वर्तते। कश्चन राजा काञ्चन भारवाहकं दृष्ट्वा पृच्छति, भूरि भारभराक्रान्तः तव स्कन्धो न बाधति
तथा सपदि भारवाहक उत्तरेति न तथा बाधते राजन यथा बाधति बाधते अनिनापि ज्ञायते तस्मिन् पुराकाले सामान्योऽपि जनः संस्कृतभाषां जानाति स्म अन्ते अहम् एतावदेव ब्रवीमि यदि वयम् अनेकतायाम् एकतायाः परिदर्शनं कर्तुं वाञ्छामः भाषागतं वैमनस्यं दूरीकर्तुम् इच्छामस्तर्हि अस्याः प्रचारः कर्तव्यः तदर्थम् अस्माभिः सर्वैरपि संस्कृतभाषायैव व्यवहारः कर्तव्यः इयं भाषा लोकभाषारूपेण प्रतिष्ठापनीया इत्युक्ता विरमामि जयतु संस्कृतं जयतु संस्कृतिः मम नाम रोहित डुमरी अस्ति अहं श्री दुर्गा संस्कृत वेद वेदांग विद्यापीठस्य लुम्बिनी प्रदेशस्य रूपन्देही जनपदान्तर्गतस्य तिलोत्तमा चौदा दुर्गानगरस्य 10मा कक्षायाम् अधीयमानः छात्रः अस्मि। जयतु संस्कृतम् आन्दोलनस्य हीरकजयन्ती महोत्सवावसरे समायोजितायां वक्तृत्वकलाप्रतियोगितायां संस्कृतशिक्षायाः महत्त्वमिति विषयम् अवलम्ब्य द्वित्रिः शब्दैः सुमतम् उपस्थापयितुम् उद्यतोऽस्मि। सम् उपसर्गपूर्वकात् डुक्रियकरणे इत्यस्मात् धातोः कतप्रत्यये कृते संस्कृतशब्दो निष्पद्यते। अयं संस्कृतशब्दः परिष्कृतार्थं परिमार्जितार्थं च बोधयति। संस्कृतस्य शिक्षा इति विग्रहे षष्ठी तत्पुरुषसमासे कृते संस्कृतशिक्षा इति पदं निष्पद्यते। पदेऽस्मिन् आगतेन संस्कृतशब्देन संस्कृतभाषा एव बुध्यते। अतः संस्कृतभाषायाः या शिक्षा तस्याः महत्त्वम् इत्यर्थः लभ्यते। निखिलासु भाषासु संस्कृतभाषा एव प्राचीनतमा भाषा अस्ति। इदानीं विश्वस्मिन् याभिः भाषाभिः व्यवहारः क्रियते तासां सर्वासां भाषाणां जननी संस्कृतभाषा एव। अस्याः भाषायाः कृते देवभाषा गिर्वाणवाणी शूरभारती भारतीविद्या इत्यादीनां पदानां शास्त्रेषु कोशेषु च प्रयोगो दरीदृश्यते। देवाः अपि अस्याम् एव भाषायां व्यवहारं कुर्वन्ति। अतः इयं भाषा देवभाषा अमरभाषा सुरभारती इति पदैः प्रथिता अस्ति। अस्याः भाषायाः प्रशंसा न केवलं भारतीयैः विद्वद्भिः विहिता अपि तु पाश्चात्यैः विद्वद्भिः अपि अस्याः बहुत्र मुक्तकण्ठेन प्रशंसनं विहितम्। पाश्चात्य विद्वान् होरेस् एम् एन् विल्सन् महोदयः अस्याः प्रशंसनं विदधन् कथयति न जाने विद्यते किं तन्माधुर्यमत्र संस्कृते सर्वदैव समुन्मत्ता येन वैदेशिका वयम्। यावद् भारतवर्षं स्यात् यावद् विन्ध्य हिमालयौ यावद् गङ्गा च गोदा च तावत् स्थास्यते संस्कृतम् इति। तस्य विदुषः कथनमस्ति यत् यावद् पर्यन्तं भारतवर्षं स्थास्यति यावत् पर्यन्तं गङ्गादयः नद्यः प्रवहन्ति तावत् पर्यन्तं संस्कृतभाषा स्थास्यति। अनेन कथनेन पाश्चात्याः विद्वांसोऽपि संस्कृतस्य अमृतत्वं स्वीकुर्वन्ति। अतः संस्कृतभाषा अमरभाषा अस्ति। अधुना अस्याः भाषायाः प्रयोगाधिक्याभावात् केचन आधुनिकाः विद्वांसः अस्याः मृतभाषात्वकथने तत्पराः सन्ति, परन्तु कथञ्चिदपि कदाचिदपि तेषां मृतभाषात्वकथनं सङ्गतं भवितुं नैवार्हति। यतोहि अस्याः भाषायाः अध्ययनं न केवलं भारतदेशे नेपालदेशे च भवति अपि तु जर्मनी अमेरिका प्रभृतिषु पाश्चात्यदेशेषु अपि अस्याः अध्ययनं समीचीनतया प्रचलितमस्ति। मया श्रुतं यत् जर्मनी देशे 4 विश्वविद्यालयेषु संस्कृतभाषायाः अध्ययनं प्रचलति। अतः केषाञ्चित् आधुनिकविदुषाम् अस्याः भाषायाः मृतभाषात्वकथनं सर्वथैव निरर्थकम् अस्ति। अस्माकं जन्मनः आरभ्य मृत्युपर्यन्तं तथा मृत्योः अनन्तरमपि ये संस्काराः भवन्ति ते सर्वे संस्काराः संस्कृतभाषायाम् एव भवन्ति। अस्माकम् 18 पुराणानि 18 उपपुराणानि षड्दर्शनानि नीतिशास्त्राणि धर्मशास्त्राणि स्मृतिशास्त्राणि उपनिषदादीनि ग्रन्थरत्नानि अपि अस्यामेव भाषायां विरचितानि सन्ति। ऋग्यजुः सामथर्वाख्याः अपौरुषेयः 4 वेदाः अपि अस्यामेव भाषायां ग्रथिताः सन्ति। तेषां निखिलानां शास्त्राणाम् अवबोधनाय व्यवहार सम्पादनाय च संस्कृतभाषायाः अध्ययनं परमम् आवश्यकं विद्यते। महाभाष्यकारेण पतञ्जलिना स्वविरचिते व्याकरण महाभाष्य नामके ग्रन्थरत्ने उक्तं ब्राह्मणेन निष्कारणो धर्मः षडङ्गो वेदो ध्येयो ज्ञेयस्य इति। अर्थात् ब्राह्मणैः निष्कारणं वेदानां वेदाङ्गानां च अध्ययनं कर्तव्यमेव। ब्राह्मणानाम् इदमेव धर्मम् अस्ति। ब्राह्मणैः न केवलं षडङ्गवेदस्य अध्ययनं कर्तव्यम् अपि तु तस्य ज्ञानमपि विदधातव्यम्। मानवमात्रस्य धर्मार्थकाममोक्षाख्या 4 पुरुषार्थाः सन्ति। तेषु 4 पुरुषार्थेषु मध्ये परमपुरुषार्थः अस्ति मोक्षः। वेदान्तशास्त्रेषु मोक्षस्य परिभाषा अनेन प्रकारेण विहिता अस्ति। दुःखस्य आत्यन्तिकी निवृत्तिः परमानन्दस्य च प्राप्तिः इति। अर्थात् पिपीलकात् आरभ्य ब्रह्मणः पर्यन्तं सर्वे प्राणिनः दुःखस्य आत्यन्तिकीं निवृत्तिं परमानन्दस्य च प्राप्तिम् ईहन्ते। अतः तदवस्था कथं लभ्येत इति धिया सर्वे जन्तवः अहर्निशं प्रयतमानाः दरीदृश्यन्ते। तस्मात् कारणात् परमपुरुषार्थ मोक्षप्राप्त्यर्थम् अपि संस्कृतस्य ज्ञानं नितान्तम् आवश्यकं भवति।
अस्याः भाषायाः महत्त्वप्रतिपादनपरकः एकः श्लोकः अस्ति। जानाति विविधा भाषा जानाति विविधः कलः आत्मानं स न जानाति यो न जानाति संस्कृतम् इति। अर्थात् यः जनः नेपाली हिन्दी फ्रेञ्च आङ्ग्लादि भाषाः नृत्यादि कलाः जानाति परन्तु यदि संस्कृतं न जानाति चेत् स जनः आत्मानं ज्ञातुं समर्थः भवितुं नैवार्हति। अतः आत्मज्ञानाय अपि संस्कृतस्य ज्ञानम् आवश्यकम्। इदानीन्तनानां जनानां कृते तु संस्कृतशिक्षायाः महती आवश्यकता विद्यते। यतोहि इदानीं युवकाः युवत्यः बालाः वृद्धाश्च सर्वे मानवाः संस्कारविहीनाः सन्ति। ते सर्वे भोगम् एव परमं पुरुषार्थं मन्यन्ते। युवकाः कुसंस्कारे कुलते कुपथे च संलग्नाः दृश्यन्ते। युवत्यः अपि संस्कारविहीनाः भोगनिमग्नाः पाखण्डरताश्च दरीदृश्यन्ते। अतः अस्माकं युवकाः युवत्यः बालाः वृद्धाश्च सुसंस्कृताः स्युः इति धिया देशे देशे ग्रामे ग्रामे गृहे गृहे च संस्कृतभाषायाः प्रचारः प्रसारश्च आवश्यकः अस्ति। संस्कृतस्य प्रसाराय च नेपाले भारते च यानि गुरुकुलानि सन्ति तेषां गुरुकुलानां संरक्षणं सर्वकारेण कर्तव्यम्। तदा एव संस्कृतस्य ज्ञानं स्वस्य संस्कारस्य च ज्ञानं सर्वेषां जनानां कृते सुलभं भवति। एतावदेव उक्त्वा संस्कृतस्य एकं श्लोकं गायन् विरमामि। गृहे गृहे संस्कृतगर्जनं स्यात् मुखे मुखे संस्कृतनर्तनं स्यात् बालोऽपि ब्रूयात् तरुणोऽपि ब्रूयात् वृद्धोऽपि ब्रूयात् खलु विश्वभाषां वृद्धोऽपि ब्रूयात् खलु विश्वभाषां जयतु संस्कृतम्। ओम्। अस्याः सभायाः सभापत्यमलङ्कुर्वाणाः सभापति महोदयः आतिथ्येन सभां सभाजितवन्तः प्रमुखातिथयः समुपस्थित्य कार्यक्रमस्य शोभां प्रवर्धयन्तु तिथिवर्याः निरक्षरविवेकं विदधानाः राजहंसोपमेयाः निर्णायकमण्डलाः विजयश्रतं कामयमानाः प्रतिस्पर्धिनः सखायः संस्कृतानुरागिणो महानुभावाश्च अद्य जयतु संस्कृतम् इत्याख्या गौरवमया संस्थया समायोजितायां वक्तृत्वस्पर्धायाम् अहं स्वकीय मनसि उत्पन्नान् विचारान् प्रस्तोतुम् उपस्थितोऽस्मीति महत् गौरवानुभूतिं नितरां प्रसादयति मे चेतः। अविलम्बेन अहं भवतां चेतो मम शीर्षकं प्रति नयामि। अद्य मम वक्तृतायाः शीर्षकं वर्तते मम देशः मम गौरवम् इति। सर्वप्रथमम् अहं मम देशं परिचाययन् अस्मि। कीदृशो वर्तते मे देशः। नद्याः तीरे सुवर्णसैकतानां समुत्पादने समर्थो वर्तते मे देशः। गृहप्राकारेषु पतितेभ्यः खगानाम् उच्चारेभ्यः अश्वत्थवृक्षस्य रोपणे प्रवर्धने च समर्थो वर्तते मे देशः। अवकरस्थानेभ्यः अलाबु कर्कारु कुष्माण्डादीनां समुत्पादने समर्थो वर्तते मे देशः। जलघाटिकातो विद्युदुत्पादने मेषचमरादिभ्यः ऊर्णोत्पादने च समर्थो वर्तते मे देशः। विश्वशान्तेः अग्रदूतस्य गौतमबुद्धस्य पञ्चशीलसिद्धान्तैः संरक्षितो वर्तते मे देशः। विदेह राजकुमार्याः सीतायाः हरिततार्गविदाय भृक्कुट्याः च धनुषा पवित्रतः तदा देशैः प्रदर्शितमार्गश्च वर्तते मे देशः। जनक व्यास वाल्मीकि याज्ञवल्क्य अष्टावक्रादीनां तपस्या ज्ञानेन च मस्तकं सकरे नीतो वर्तते मे देशः। संसारमेण जीवनपद्धतिं शिक्षयन्त्या पौरस्य संस्कृतेः विश्वसेव चिन्तनशक्तिं प्रवर्धयतां पौरस्य दर्शनानां वसुधैव कुटुम्बकम् आत्मवत् सर्वभूतेषु केवलाग भवति केवलादि इत्याद्याविर्विचारैः जगदेव साम्यवादं शिक्षयन्त्या पौरस्य सभ्यतायाश्च जनको वर्तते मे देशः। दक्षिणोत्तमाभ्यां विपुलराज्याभ्यां कृतेपि पारतन्त्रोपभोगे वीराणां रुधिरैः संरक्षित स्वातन्त्र्यो वर्तते मे देशः। उत्तरस्यां दिशि वर्तमानानां हिमालयानां सौन्दर्यातिरेकेण मध्ये वर्तमानानां पर्वतानां हरितलालित्येन दक्षिणभागे वर्तमानस्य मध्यदेशस्य चारुणा पितिम्ना च आवर्षं प्रवर्धित सौन्दर्यो वर्तते मे देशः। सभ्याः अत्र प्रतिगृहं मन्दिरं वर्तते प्रतिप्रस्तरं देवाः सन्ति प्रतिशिखरं स्वर्गो वर्तते प्रतिवनस्पति औषधं वर्तते प्रतिपदं च गूढा सम्पत् वर्तते। अत्र किं नास्ति देवकोटा कथयति। अत्र शेक्स्पियर हलं कर्षेत् तिष्यन टर्नरो मे साञ्चारयेतां प्रतिगुहं सुकाराताः चिन्तनरताः स्युः। कालिदासस्य आषाढस्य 15 दिने गीतं गान भवेत्। अत्र साण्डो दारुकाणि वहति हेलेन केलर वनेषु गीतं गायति। अत्र अनेकाः सावित्र्यः सन्ति यासां कथा केनचिदपि श्रुता नास्ति। अत्र अनेकानि काव्यानि सन्ति यानि लिखितान्येव न सन्ति न च कदाचित् लिखितानि भविष्यन्ति। इदृक् परिचयवान् मे देशः। मम देशस्य परिचयादेव ज्ञातुं शक्यते यन् मम देशः किमर्थं मम गौरवमस्तीति। यस्य त्रिकोणद्वययुतया पताकया संसारे चन्द्रसूर्ययोः अवस्थिति पर्यन्तम् अस्य अस्तित्वं सूच्यते। अयि मान्याः यो मम देशं स्वल्पं कथयति तमहं मणे। कनिनिकायाः मिष्टभाषिणः शिशोः हृत्केन्द्रस्य ओंकारबिन्दोश्च स्वल्पत्वं शिक्षयितुम् इच्छामि। तत्रापि मम जन्मभूमि मम जननी तुल्या महन्महिमान्विता वर्तते। यथा अनेकविधानां पुष्पाणां कर्तनेन शोभनामाला जायते तथैव मे देशोऽपि अनेकजातीनाम् अनेकधर्माणाम् अनेकसम्प्रदायानाम् अनेकसंस्कृतीनां च जनानाम् एकतया निर्मितो वर्तते।
अनेकतायाम् एकत्वेन मम देशः सहिष्णुताया अद्वितीय उदाहरणम् अस्ति। अत्र मन्दिरं चैत्यं पूजयति, चैत्यं मस्जिदं नमति, मस्जिदं गिर्जागृहं प्रार्थयति, गिर्जागृहं च मन्दिरं वन्दते। अतो मम देशः सद्भावेन समुन्नतो वर्तते। शरणागतानां संरक्षणस्य मैत्रीमिच्छतां मित्रतायाश्च सिद्धान्तो मम देशे प्रतिगृहं विराजते। अतिथिदेवो भव इति मूलमन्त्रं मनसि निधाय चलन्तो मम देशः वास्तव्यः शत्रुवपि आतिथ्यं कुर्वते। सगरमाथाख्येन हिमालयेन मम देशस्य शिरः सर्वदा उच्चं विहितम् अस्ति। ह्यातृङ्गसदृशानेके निर्जराः मम देशस्य प्राकृतिकसौन्दर्यं नैरन्तर्येण प्रवर्धयन्तो विद्यन्ते। पशुपतिनाथ, मुक्तिनाथ, लुम्बिन्यादीनि अनेक तीर्थस्थलानि मम देशं प्रति सदा आस्थापतां ध्यानम् आकर्षन्ति। मम शिरः सर्वदा उच्चं विहितम् अस्ति। तेन अहं ह्याटं न वाञ्छामि। दौराविधं वस्त्रं मम वक्षः सर्वदा आयतं करोति। तेन अहं शर्ट टी-शर्ट आदीन् नेच्छामि। मम लज्जाया गोपने शौर्वालाविधं वस्त्रं मेव प्रभुतम् अस्ति। तेन अहं पाण्ड्याख्यं वस्त्रं नाभिलषामि। तेन मम देशस्य सर्वाण्यपि वस्तूनि मम गौरवं वर्धयन्ति। अतो मम देशः, मम नेपालः, मम जन्मभूमि, मम गौरवम् अस्ति इत्येव उक्त्वा अधुना विच्छाय भवामि। धन्यवादः। जयतु मम देशः, जयतु संस्कृतम्। सरल भाषा संस्कृतं, सरस भाषा संस्कृतं, सरल सरस मनोहर मंगल देव भाषा संस्कृतं। धन्यवादः। सभायाः अस्याः अध्यक्षमहोदयाः, प्रमुखभूषणाः, प्रमुखातिथयः, विशिष्टातिथयः, अन्ये अतिथयः, विवेकिनो निर्णायक गुरवः, अन्ये गुरवः, मम सखायः, मातरः, पितरश्च। संस्कृत परिवर्धनाय जयतु संस्कृतमिति संस्थया समारब्धे अस्मिन् कार्यक्रमे श्री परमानंद संस्कृत गुरुकुल विद्यापीठस्य छात्रोऽहं ऋषि अधिकारी अद्य संस्कृत शिक्षायाः महत्त्वविषये किमपि वक्तुं वाञ्छामि। सभाध्यक्ष महोदय, विश्वस्मिन् बह्व्यः भाषाः सन्ति। तासु सर्वासुपि भाषासु या भाषा सम्यक् वर्तते, विशुद्धा, दोषरहिता, वैज्ञानिकी, सरसा, सरला, कुत्रचित् अतिशय दुस्तरा, सर्वविधा वैभवपूर्णा च वर्तते, सा एव भाषा संस्कृत भाषा इति विज्ञातारः मन्यन्ते। समुपसर्गपूर्वकात् करोतेः कर्मणि निष्ठायां भूषणार्थे सुटि संस्कृत शब्दो विनिष्पत्तिं वदते। व्युत्पत्तेः अस्याः भाषायाः अलङ्कृतत्वं सिद्ध्यति। एतादृश्याः संस्कृताख्यायाः भाषायाः शिक्षा एव संस्कृत शिक्षा इत्युच्यते। यद्यपि शिक्षा शब्द वैदिकनियम प्रतिपादके ग्रन्थविशेषे वेदाङ्गविशेषे वा प्रसिद्धः, तथापि नात्र स शब्दो विपरीतः। अत्र शिक्षा पदार्थ शिक्षणं, विद्योपादानं, विद्याग्रहणम् इत्येव। अत्र च संस्कृत शिक्षायाः तात्पर्यं न केवलं संस्कृत भाषायाः ज्ञाने, अपि तु संस्कृत भाषायां वर्तमान तत्त्वानां ज्ञाने परिशीलने चेति बोध्यम्। संस्कृतं नाम दैवी वाक् अन्वाख्याता महर्षिभिः इति वचनरीत्या संस्कृतस्य देवभाषात्वं सिद्ध्यति। एवम् अस्माकं पूर्वजानां भाषा सर्वप्राचीना च भाषा संस्कृत भाषा। इयमेव वैदिक सनातन भाषा, देव भाषा, वेद भाषा, अमृत भाषा, सरस सरल मनोहर गिर्वाण भारती च वर्तते। सर्वप्राचीनो वेद ऋग्वेदः अस्यामेव भाषायाम्। एवं चत्वारो वेदाः, वेदाङ्गानि, उपनिषदः, पुराणानि, उपपुराणानि, धर्मग्रन्थाः, नीतिशास्त्रं, तर्कशास्त्रम्, अनेकानेक साहित्यग्रन्थाः, व्यास, कालिदास, अश्वघोष, अम्बिकादत्त, दण्डी, भवभूति, अनेकानेक कवीनां रचना, व्याकरणरत्नं सर्वमपि अस्याः भाषायाः शोभां ददाति। एतादृश्याः भाषायाः शिक्षा संस्कृत शिक्षा गरिमामयी श्रेष्ठा चेति शिष्यति। महोदय, एकं तथ्यं वर्तते यत् मानवः भाषायाः माध्यमेन एव सकलं ज्ञानं लभते इति। यस्याः भाषायाः आश्रयेण सज्ञानं लभते, यदि सा भाषा अवैज्ञानिकी अपूर्णा च अस्ति, तस्याः भाषायाः तत्त्वानि न सन्ति, तदा भाषावद् तस्य ज्ञानम् अपूर्णं, ज्ञानवच्च व्यवहारः अपूर्णः, जीवनम् अपूर्णं, निष्फलं च भवति। अतः भाषायाः श्रेष्ठत्वम् अपेक्षितं। एतादृशी च भाषा संस्कृतमेव। तस्मात् अस्याः महत्त्वं स्वयमेव सिद्ध्यति। यदा संसारे आधुनिक सुसाङ्ख्यस्य परीक्षणक्रमे कस्य भाषायाः प्रयोग इति विषये चर्चा परिचर्चा बभूव, तदापि संस्कृतमेव सर्वमान्यं वर्तते। संस्कृते शब्दस्य भाण्डागार अस्ति। अत्र कस्यापि जनस्य चरित्रम् अधिकृत्य तस्य रचना, तस्य पाठविषयः ज्ञातुं शक्यते। यथा जटाकटा हसभ्रम इति रावणस्य रचना, न मन्त्रं नो यन्त्रमिति भगवतः शङ्कराचार्यस्य। महोदय, अधुना यद्यपि वयम् अस्याः भाषायाः महत्त्वं न जानीम, संस्कृत शिक्षायाः महत्त्वं न जानीम, तथापि वैदेशिकाः मुक्तकण्ठेन एनां प्रशंसन्ते, पठन्ति च। यच्च विल्सन महोदयेन उक्तं च, न जाने विद्यते किं तन्माधुर्यमत्र संस्कृते, सर्वदैव समुन्मत्ता येन वैदेशिका वयम्। मुस्लिम विचारक बदरुद्दीन तैयबः अपि समेषां भारतीयानां संस्कृत ज्ञातुं वाञ्छति।
एवं केचन अस्याः भाषायाः संस्कृतशिक्षायाः श्लोकमधिकृत्य चतुर्दिनं यावत् नृत्यन्ति। शोपेनहावर महोदयः पाश्चात्यचिन्तकः उपनिषदाम् आत्मैक्यचिन्तनं प्रशंसते। सम्प्रति वैदेशिकाः जागरूकाः सन्त अस्याः शिक्षायाः अध्ययने अध्यापने च प्रवीणाः। तदा वयम् अस्याः शिक्षायाः मूलभाषिणः आदिभाषिणश्च हिमालयवासिनः अपि जागरूकाः भवामः। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी अयं निजः परो वेति गणना लघुचेतसा उदारचरितानां तु वसुधैव कुटुम्बकम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। तदेवाग्निस्तदादित्यस्तद्वायुस्तदु चन्द्रमा यत्र विश्वं भवत्येकनीडम् सत्यं वद अतिथि देवो भव इत्यादि उदात्त विचाराणां धनिका वयं स्वकीय मूलधनं गोपायेम। अनेन विश्वबन्धुत्वं पुनः भजेमहि। अनेन च संस्कृत शिक्षायाः महत्त्वं विपुलं गौरवं स्वयमेव सिद्ध्यति। क्व संस्कृत शिक्षार्णवः महान् क्व च मम धीषणा अतो नाहम् एनां जाने तथापि वक्तुं प्रयते। अन्ते च संस्कृत शिक्षायाः वैशिष्ट्यं परिज्ञाय अस्माभिः जागरूकैः भाव्यम्। हस्ते स्वर्णस्थालीं गृहीत्वा भिक्षाटनं कथं शोभते। अस्तु ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। जयतु संस्कृतम् इत्येतया संस्थया आयोजितायाम् अस्यां संस्कृतभाषण प्रतियोगितायाम् अहं देवघट्टस्य वेदाङ्गविद्यालयात् रञ्जनः गौतमः आदरणीया अस्याः संस्थायाः समे पदाधिकारिणः तथा मां प्रेक्षमाः समेऽपि प्रेक्षकाः अहमिदानीमत्र एतया संस्थया निर्दिश्यमानेषु त्रिषु विषयेषु मध्ये संस्कृतशिक्षायाः महत्त्वम् इत्यस्मिन् शीर्षके सधारणम् अभिवदन्नस्मि। समपसर्गपूर्वकात् करणार्थकात् धातुतः यदा अस्माभिः कर्मनिर्धक्तप्रत्यये विधीयते तदा संस्कृतशब्दो निष्पद्यते। विद्वद्भिः शब्दस्य एतस्य नैके विग्रहावेताः न साध्यन्ते। सम्यक् कृतं, समीचीनं कृतं, सुपात्रं कृतं, समृद्धं कृतं, साधु कृतं, शोभनं कृतं इत्यादयः। संस्कृता च सा शिक्षा संस्कृत शिक्षा शिक्षायां परम प्राचीनतमा जगदाद्य शिक्षा अमरवाणी गिरिवाणवाणी देवभाषा इत्यादिभिः बहुभिः सुनामभिः परिचीयते। जगति यावत्यपि शिक्षाः वरीवर्त्यन्ते तासां शिक्षाणां जननी संस्कृत शिक्षा एव न अन्या। महोदयः अस्यां धरण्यां संस्कृत शिक्षातिरिक्तः यावत्यपि शिक्षाः वरीवर्त्यन्ते अथवा वरीवृत्तेरन् समाः शिक्षा अहं कथयामि भौतिकसुखाय एव द्रव्याय एव, किन्तु संस्कृतशिक्षा आत्मतत्त्वज्ञानाय एव। संस्कृतशिक्षातिरिक्ताभिः समाभिः शिक्षाभिः आत्मज्ञानं कर्तुं नैव शक्यते, नैव शक्यते, नैव साधि। किन्तु संस्कृतशिक्षा यादृशी शिक्षा सा आत्मज्ञानम् अवगमयति, स्वकर्तव्यतां बोधयति, संस्कारं वेदयति, मातृदेवभावः पितृदेवभावः आचार्यदेवभावः स्वाध्यायप्रबलः सत्यं परं धीमहि इत्यादीनि शिक्षयति इति एतस्याः भाषायाः महद्वैशिष्ट्यम्। अतः एतस्याः भाषायाः मन्मत् वरीवृत्यते। महोदयः जगति संस्कृतशिक्षा एव एका शिक्षा सा नारीजनान् देवतुल्यं मानयति। इतरैः वैशिष्ट्यैः अन्यासु भाषासु नैव भूयते, नैव भविष्यते, नैव अभावि। मनुष्याणां जीवने यावन्तपि संस्काराः अनुष्ठीयन्ते ते सर्वे संस्काराः संस्कृतभाषया एव सम्भवन्ति, न अन्याभिः भाषाभिः। मनुष्यजीवनस्य चरमलक्ष्यस्य अर्थात् पुरुषार्थानां घटकभूतस्य मोक्षस्य प्राप्तये अपि एषा शिक्षा परम आवश्यकी भवति। महोदयः यदि एतस्याः भाषायाः एतस्याः शिक्षायाः महत्त्वं न वर्तते चेत् एषा शिक्षा अनावश्यकी वर्तते चेत् जयतु संस्कृतम् इत्येतया संस्थया 15 दिवस संस्कृतपरीक्षणं किमर्थं प्रस्तूयमानं वर्तते, किमर्थं क्रियमाणं वर्तते, कथ्यतां निगद्यताम् उत्तराम्। पुरा महर्षिभिः एताम् एव भाषाम् अवगत्य बहवः ग्रन्थाः विरचिताः, लिखिताः, प्रणीताः सन्ति। यदि एषा शिक्षा महत्त्वहीना अनुपादेया वर्तते चेत् तर्हि किमर्थम् अङ्गीचक्रे निगद्यताम्। इतोपि ज्ञायते यत् एतस्याः भाषायाः महत्त्वं वरीवृत्यते। भाषा मधुरा मुख्या दिव्या श्रेष्ठा वर्तते। उक्तं च भाषासु मधुरा मुख्या दिव्या गिर्वाण भारती। किन्तु अस्माभिः तस्याः भाषायाः माधुर्यत्वं, वैज्ञानिकत्वं, सुष्ठुत्वं, दिव्यत्वं, श्रेष्ठत्वं न ज्ञायते अस्माभिः। वैदेशिकीं संस्कृतिं
वैदेशिकं संस्कारं वयम् अङ्गीकुर्वाणः स्मः। अस्माभिः स्वपुत्रेभ्यः सुष्ठुज्ञानं नैव दीयमानं वर्तते। अस्माभिः एतस्याः भाषायाः वैशिष्ट्यानि अवगतानि न ज्ञातानि। उक्तं च न जाने विद्यते तत् माधुर्यम् अत्र संस्कृते। सर्वदैव समन्मत्ता येन वैदेशिका वयं, सर्वदैव समन्मत्ता येन वैदेशिका वयम्। एषा समस्या, एषा विडम्बना अस्माभिः समहि बहिष्कार्या समाधेया। अस्माभिः स्वसंस्कृतिम् अङ्गीकुर्वाणैः भाव्यम् समयैः स्वकर्तव्यलीनैः भाव्यशिष्ट तेरपि स्वकर्तव्यं स्वधर्मं न विस्मर्तव्यम्। यदि एतेषां भवति चेत् संस्कृतशिक्षा जगति सर्वत्र सर्वदा भाति भाष्यति। सर्वे संस्कृतशिक्षायाः महत्त्वं वैशिष्ट्यम् अवगच्छन्ति, अवगमिष्यन्ति। वैदेशिकाः अपि अवगमिष्यन्ति। महोदयः, लोककल्याणाय संस्कृतशिक्षा एव परमावश्यकी भवति। नमो नमः। मम नाम गोपालः अस्ति। अहं श्रीकान्ति भैरव गुरुकुलस्य छात्रः अस्मि। ॐ नाना भवतो सानौ भुनक्तो शावेर्यङ्करवावहै तेजसेनावधीतमस्तु मा विद्विषावहै। अस्याः सभायाः महाभागाः प्रमुखातिथयः मन्त्रे विराजमाना अन्ये विशिष्टाश्रयश्च एवं विवेकपरायणा निष्पक्षा निर्णायकवर्गाः तथा मम प्रतिस्पर्धी प्रिय मित्राणि च। अद्य अहं जयतु संस्कृतम् इत्यस्याः संस्थया समायोजिते वक्तृकला इति कार्यक्रमे सम्प्रस्थाय संस्कृतस्य शिक्षायाः महत्त्वम् इति शीर्षकम् अवलम्ब्य कञ्चित् सोमनगतं विचारं गुरुकुलात् सम्प्राप्तं स्वानुभवं च प्रकटीकर्तुं वाञ्छामि। संस्कृतभाषा विश्वेषां प्राचीनतमा भाषा वर्तते। संस्कृतवाङ्मयं सर्वेषां मानवजातीनाम् अमूल्यनिधिरस्ति। अस्माकं राष्ट्रस्य तु प्राण एव अस्ति। अस्य राष्ट्रस्य द्वे प्रतिष्ठे विद्यते, एकं संस्कृतम् अपरा संस्कृतिश्च। संस्कृतिः संस्कृते प्रतिष्ठता वर्तते। संस्कृतम् अनन्तरा संस्कृतेः संरक्षणं महत् काठिन्यम् अनुभूयते। अतः अस्य राष्ट्रस्य महतो गौरवस्य संरक्षणार्थमपि संस्कृतभाषायाः आवश्यकता दरीदृश्यते। इयं भाषा परिष्कृता वर्तते। इयं भाषा नित्यं नूतना वर्तते। इयं भाषा व्याकरणादि दोषरहिता वर्तते। इयं भाषा देववाणी, सुरभारती, गिर्वाणवाणी इत्याद्यैः नामभिः लोके व्यवह्रियते। इयं भाषा ऋषीणां देवानां धार्मिकमहापुरुषाणां च तपस्थलीभूतस्य अस्य राष्ट्रस्य ऐक्यमपि साधयति। अस्माकं धर्मप्रवृत्तिभिः मृत्युपर्यन्तं यावन्तः संस्काराः सन्ति ते सर्वे संस्कृतभाषामेव आबद्धाः वर्तन्ते। तस्मात् तस्य उत्थानाय जीवने संस्कारस्य अतिमहत्त्वं शास्त्रैः सम्पादितम् अस्ति। तेषु सर्वेषु संस्कृतारेषु संस्कृतस्यैव प्रयोगो भवति। एतदर्थमपि संस्कृतशिक्षया परम आवश्यकता अनुभूयते। शिक्षते अनायति शिक्षा व्युत्पत्त्या वर्तते। संस्कृतशिक्षा ज्ञानप्रदायिनी विषय प्रबोधिनी भवति। संस्कृतशिक्षा विश्वेषां सर्वेषां मानवानाम् अध्ययनं पठनं पाठं च कुर्वन्ति। संस्कृतशिक्षा संरक्षणेन तया प्रतिपादितं शिक्षां स्वतः अस्माकं हितं वाञ्छति। सर्वजनहिताय सर्वजनसुखाय संस्कृतशिक्षा सर्वत्र प्रसिद्धा अस्ति। परोपकारं पुण्यं परपीडते पापं भवतीति इयं शिक्षा अस्मान् उद्बोधयति। सदाचारं विना जीवनं पशुतुल्यं जायते। धर्मम् अन्तरा शुष्कं प्रतीयते। संस्कारं रहितं जीवनं कष्टकारं चानुभूयते। यत् तेषु सदाचार धर्मसंस्कारेषु इयं भाषा परिपूरका वर्तते। संस्कार स्रोतभूताम् इमां भाषाम् अज्ञाय मानवीय मूल्यानां क्षतिर्जायते। प्रकृतिविज्ञानं, जीवविज्ञानम्, अन्तरिक्षविज्ञानादिकं सर्वे अस्यामेव भाषायां प्रतिपादिताः वर्तन्ते। तेन वयं संस्कृतोपासकाः धन्या श्रेयं भूमिं या च संस्कृतस्य उत्पादिका वर्तते। एषा भाषा प्रायः सर्वासां भाषाणां जननी अस्ति। विश्ववाङ्मयेषु संस्कृतवाङ्मयस्य अद्वितीयं स्थानं वर्तते।
संस्कृतभाषाया अध्ययनेन अन्यासां भाषाणामपि सारल्येनैव व्यवहारः सञ्जायते। संस्कृतस्य प्राचीनतमग्रन्थाः वेदाः सन्ति। चत्वारो वेदा एतस्य एव भाषायाः गौरवं परिवर्धयन्ति। अस्यां भाषायां विपुलं साहित्यं वर्तते। कालिदासादीनाम् अनेकैः काव्यैः विश्वेषां ध्यानम् आकृष्य संस्कृतं प्रति जनरुचिं च वर्धयति। अतः संस्कृतवाङ्मय विश्वेषु प्रसिद्धम् अस्ति। वेदाः, उपनिषदः, धर्मशास्त्राणि, ग्रन्थशास्त्राणि, स्मृतिशास्त्राणि, ज्योतिषशास्त्राणि, वास्तुशास्त्राणि, चतुष्षष्टिकलाः, इतिहासादिकानि अनेकानि शास्त्राणि अत्रैव समुपलभ्यन्ते। न केवलं कर्मकाण्ड सम्बद्ध विषया एव अस्यां शोभां वर्धयन्तु। मम नाम सुरेशनारायण गौतमः। अस्यां वाग्वर्धिन्यां सभायां सभापतिरूपेण समुपस्थिताः सभापति महोदयाः, निर्णायकगुरवः, अतिथयश्च, अज्ञानान्धकारेण व्याप्ताध्वनानां पुरुषाणां ज्ञानदीपेन प्रकाशनार्थं स्थिताः गुरवः। संस्कृतमिति संस्थायाः हीरकजयन्तीवर्षोत्सवे कार्यक्रमे आयोजितायां संस्कृतवक्तृत्वकलाप्रतियोगितायां स्थापितेषु विविधविषयेषु मम देश मम गौरवः इत्यस्मिन् विषये किञ्चित् विवक्षु अस्मि। महोदयः, यथा पात्रेण उददेः विशालतां परिमातुं नैव शक्यते, तथैव मम देशस्य गौरवविषये किञ्चित् कथयितुं न शक्यते। तथापि यथाशक्यं वर्णयामि। पुराणादिषु स्वर्गविषये यादृशं वर्णनं श्रुतं तस्य प्रतिमारूपेण मर्त्यलोके मम देशः विराजति। मम देशस्य नाम नेपाल वर्तते। नेमुनिना पालितं क्षेत्रम् इति विद्वांसः कथयन्ति। जलस्रोते द्वितीयो धनिको देशोऽयं प्राकृतिकदृष्ट्यापि समृद्धतमो वर्तते। बहुभाषिकानां बहुधार्मिकाणां सङ्गमस्थलोऽयं देशः। मम देशस्य सङ्गमस्थलोऽयं देशः। अत्र स्थानि क्षेत्राणि पाराक्षेत्रं, रुरुक्षेत्रं प्रायः सर्वेषु पुराणेषु वर्णितानि। अत्र पवित्रतमाभिः नदीभिः पवित्रीकृतेयं भूमिः वर्तते। हिमवत्खण्डे नेपालमाहात्म्ये पशुपतिपुराणे च पाशुपतिक्षेत्रस्य महत्त्वं तथा वाराहपुराणे मुक्तिक्षेत्रस्य च महत्त्वं दृश्यते। त्रैलोक्यानां गरिष्ठोऽयं नेपाल इति सर्वतः इति पद्यांशेनापि नेपालस्य गरिष्ठतां प्रदर्शयति। तन्त्रमन्त्राणां जन्मस्थलोऽयं देशः वर्तते। तथा अशान्तानाम् उद्विग्नानां जनानां शान्तिशिक्षणार्थम् अस्यामेव भूमौ शान्तिदूतेति नाम्ना प्रसिद्धस्य भगवतः गौतमबुद्धस्य जन्मः सञ्जात इति। सौन्दर्यप्रियाणां जनानां सौन्दर्यमूलं तथा ज्ञानप्रियाणां जनानां ज्ञानमूलं वर्तते मम देशः। बहुभाषिकानां धार्मिकाणां जनानां सङ्गमस्थलोऽयं देशः। प्राकृतिकदृष्ट्या भौगोलिकदृष्ट्या च समृद्धमो वर्तते अयं देशः। वीरप्रसूतेयं भूमि मम गौरवस्य विषयः। पङ्के यथा कमलः निर्विकाररूपेण तिष्ठति तथैव कोलाहलहिंसाग्रसितेऽस्मिन् विश्वे मम देशः विराजति। मम देशस्य राष्ट्रियपशु गौ वर्तते। तत्र विश्वदुर्लभाः पशवः पक्षिणश्च सन्ति। मम देशस्य राष्ट्रियध्वजे सूर्यचन्द्राङ्कितः वर्तते। मम देशस्य राष्ट्रियभाषा नेपाली वर्तते। मम देशस्य उत्तरदिशि हिमालयाः रक्षरूपेण तिष्ठन्ति। मम देशस्य भगवत्या पार्वत्या जन्मस्थलोऽयं मम गौरवस्य विषयः। तथैव हिमालयात् अत्र पवित्रतमा नदी हिमालयात् प्रवहन्ति। गण्डक्याः सर्वाः शिलाः प्रतिष्ठा विनापि विष्णुस्वरूपाः। तथैव महान् दार्शनिको राजा जनकः तत्सदृशस्य विद्वान् महर्षि याज्ञवल्क्यश्च अत्राप्येव। अपशुलानां धुरीकीर्तन्या मनुष्येश्वर धर्मपत्नी जनकतनया अपि अत्रैव जन्म लेवे। अस्य देशस्य सर्वोत्कृष्टत्वे कारणम् इति। तथा मम गौरवस्य विषयः। अत्रस्थाः जनाः पशवः। अत्रस्थाः जनाः सदैव शान्तिशिक्षणार्थं तत्पराः सन्ति। वसुधैव कुटुम्बकम्, अहिंसा परमो धर्मः इत्यादि शिक्षां शिक्षयति अस्माकं देशः। अस्य देशस्य दर्शनेन आत्मानं धन्यं मन्यन्ते जनाः। तथैव हिमालयप्रदेश, पहाडप्रदेश, तराईप्रदेश इति भागत्रयेण विभागीकृतोऽयं देशः। बहुभाषिकाः जनाः, बहुधार्मिकाः जनाः अत्र मिलित्वा हसित्वा तिष्ठन्ति। अत्र अनेकतायाम् एकतायाः अनुपमा दिव्याधारा प्रवहति।
हिमालप्रदेशे औषधयः सन्ति, पहाडप्रदेशे सुशीतला प्रकृतिः वर्तते, औषधयः सन्ति, वनस्पतयः सन्ति, तराईप्रदेशे अन्नभाण्डागारं वर्तते। सर्वेषु अन्येषु देशेषु मध्ये विभूतिरूपेण शिरोधार्यः वर्तते अस्माकं देशः। नमो नमः। संस्कृतस्य कृते जीव संस्कृतस्य कृते मनः, आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम्। नमो नमः। मम नाम अमोक भट्टराई अस्ति। अहं सुनचरी जनपदान्तर्गते दराने वसामि। अहं 12 कक्षायां पठामि। श्रीमन्तः सभाध्यक्ष महोदय, अतिथयः, निर्णायकः तथा प्रियवेक्षकाः, जयतु संस्कृतं संस्थाद्वारा आयोजितायां वक्तृत्वकला प्रतियोगितायाम् अद्य अहं संस्कृतभाषा लोकभाषा भवेत् इति विषये किञ्चित् वक्तुं कामये। संस्कृतभाषा तादृशी भाषा वर्तते या च इहलोकं परलोकेन सह योजयति, ज्ञानं विज्ञानेन सह योजयति, अधर्मं धर्मेण सह योजयति, वस्तुशिक्षां मूल्यशिक्षया सह योजयति। अर्थात् वस्तुशिक्षाः सह मूल्यशिक्षां संयोज्य व्यक्तिं समाजं राष्ट्रं विश्वं च एकं निरं कारयति। हिन्दू क्रिश्चियन बौद्ध इस्लाम प्रभृतयः धर्माः आयुष्यं योजयन्ति इति कथ्यते, परं ते परस्परं हिंसन्ति, तर्जन्ति, विद्वेषं प्रकटयन्ति, अतः समग्रं विश्वं योजयितुं न शक्नुवन्ति इति निश्चितमेव। तर्हि समग्रं विश्वं योजयितुं कः शक्नोति इति प्रश्नः जागर्ति। तस्योत्तरे सहसा एव कथयितुं शक्नुमः, भाषा एव तादृशी शक्तिः अस्ति या समग्रं विश्वं योजयितुं क्षमते। अत्र कतिपय शङ्कन्ते संस्कृतभाषा हिन्दूनां भाषा वर्तते, सा कथम् आविश्वं योजयति इति, परं सा सङ्कुचिता धारणा वर्तते इति अहं मन्ये। अमेरिकादेशीयाः गौराङ्गाः संस्कृते अनुसन्धानरताः सन्ति। जर्मन्याः अन्ये अपि यूरोपवासिनः संस्कृते आकर्षिताः सन्ति। संस्कृते स्थिते दर्शने, राजनीतिकचिन्तने, अनुशासने, समाजव्यवस्थापने, योगै वसुधैव कुटुम्बकम् इति भावना विश्व सर्वे वैदेशिकाः आकर्षिताः सन्ति, किन्तु हिन्दवः अवश्यं हिन्दवः न सन्ति। अधुना सकलमानवानां रुचिः संस्कृते जागरिता वर्तते। तादृशी च भाषा संस्कृतम् एव भवितुम् अर्हति इति जनाः कथयन्तः सन्ति। वैज्ञानिकाः अपि एषा स्थिरा भाषा वर्तते, अतः प्रविधे भाषा भवितुं शक्नोति इति कथयन्तः सन्ति। अतः उत्तर अमेरिकातः दक्षिण अमेरिकापर्यन्तं, यूरोपतः अफ्रिकापर्यन्तं, एशियातः केनडापर्यन्तं यः कोऽपि योजयितुं शक्नोति चेत् सा संस्कृतभाषा एव भविष्यति इति अहं भावयामि। तादृशी समग्रं विश्वं योजयन्ती भाषा किं जनभाषा भवितुं न शक्नोति इति प्रश्नः मम मनसि प्रतिदिनं प्रतिक्षणं च जागर्ति। भवतां समाजस्य सेवकः कोऽपि उपकारी जनः अभिभावकः भवितुम् अर्हति चेत् भाषा अपि संरक्षणे भवितुं शक्नोति इति मम दृढनिश्चयो वर्तते। तथापि समयस्तु विपरीत वर्तते इति वयं जानीमः एव। अधुना कस्यापि दुष्टस्य दुष्टता प्रचाराय यत्नः नावश्यकः, कस्यापि मिथ्यापवादस्य अपवाद प्रचाराय अपि व्यायामः नावश्यकः, परं ज्ञानस्य प्रचाराय पुनः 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 प्रयत्नः आवश्यकः दृश्यते। अतः संस्कृतभाषायाः महत्त्वप्रचाराय अपि अधिकः प्रयत्नः आवश्यकः प्रतीयते। तर्हि संस्कृतं जनभाषा भवेत्, एतदर्थं किं विधेम इति विषये अहं किञ्चित् वदामि। सर्वैरपि जनैः संस्कृतस्य पदं, वाक्यं, क्रिया वा प्रतिदिनं प्रयोक्तव्यं, यतोहि भाषादेव भाषा जीविष्यति। वाक्यादिकं नायति चेत् संस्कृतश्लोकः, नीतिपद्यं, स्तुतिपद्यं, मङ्गलपद्यं वा प्रतिदिनं सस्वरं ज्ञेयम्। संस्कृतभाषा ज्ञानाय अधुना विभिन्नाः अन्तर्जालमाध्यमाः, पुस्तकानि, अन्यानि साधनानि च प्राप्यन्ते, तेषां प्रयोगः कार्यः। सामुदायिक विद्यालयैः, संस्थागत विद्यालयैः प्रथमकक्षातः एव संस्कृतभाषा पाठनीया। संस्कृतभाषा हिन्दूनामेव भाषा वर्तते, एषा च मृतभाषा वर्तते इति भ्रमपूर्णा धारणा त्यक्तव्या। अनेन प्रकारेण कार्ये कृते संस्कृतं जनभाषा भवितुं शक्नोति इति मम विचारः वर्तते। अस्तु, धन्यवादः। जयतु संस्कृतम्। जयतु संस्कृतं। लोकभाषा मान्यः सभाध्यक्ष महोदयः, सञ्चालकः, अन्य अतिथयः, अहं झापा-जनपदस्य बुद्धशान्तिग्रामपालिकातः पूजा नेपालः वदति अस्मि। मम विषयः संस्कृतं लोकभाषा भवेत्। वास्तवतः एषा भाषा लोकभाषा अस्ति, आसीत्, भविष्यति च। एषा भाषा सर्वभाषाः जननीम् अस्ति। एषा भाषा न केवलं ब्राह्मणानां, न केवलं नेपालिकानां, एषा भाषा देवभाषा, एषा भाषा विश्वभाषा, लोकभाषा। पूर्वकाले यदा शङ्कराचार्यः मण्डनमिश्रस्य गृहं पृच्छत्
पठन्ति स्म तदा जलं नेतुम् आगताः महिलाः श्लोकद्वारा एव उत्तरं प्रयच्छन्ति। इदानीमपि गुप्तरूपेण सर्वत्र एषा भाषा अस्ति। वयं जागरणं कुर्मः। एषा भाषा लोकभाषा भवेत्। संस्कृतस्य सहयोगेन विना विविधाः भाषाः न चलन्ति। हिन्दी, तमिल, गुजराती, भोजपुरी भाषायामपि संस्कृतस्य सहयोगेन गतिः न भवति। आङ्ग्लभाषायाम् अपि बहवः संस्कृतस्य शब्दाः सन्ति। केचन अपभ्रंशरूपेण, केचन तथैव। उदाहरणरूपेण माता च मदरा प्रोक्ता, पिता फादर उच्यते, भ्रातरः ब्रदरः गेयः, सुंसा सिस्टर उच्यते, अक्षि आई इति गेयः, हस्ता हेण्ड इति कथ्यते, नासिका नोज इत्येव गो गच्छ कथ्यते। केचनः कथयन्ति एषा भाषा मृतभाषा, किन्तु ये कथयन्ति मृतभाषा ते एव मृतः। वयं जागरणं कुर्मः। किं न भवति? वर्तमान इस्राएल देशे हिब्रू भाषायां केवल 13 जनानां प्रयासेन तत्र राष्ट्रभाषा जातः। वयमपि संस्कृतेन सम्भाषणं कुर्मः, संस्कृतं पठामः, संस्कृतं लिखामः, संस्कृतं लोकभाषा भवेत्। अतः वयं संस्कृतेन सम्भाषणं कुर्मः, ब्रूमः, लिखामः, पठामः। संस्कृतं भविष्यकाले च भविष्यति। संस्कृतेन सम्भाषणं कुरु, जीवनस्य परिवर्तनं कुरु। जयतु संस्कृतं लोकभूतये, जयतु संस्कृतं राष्ट्रभूतये, जयतु संस्कृतं विश्वभूतये, जयतु संस्कृतं आत्मभूतये। अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना। वयं संकल्पं कुर्मः, संस्कृतं रक्षामः, संस्कृतं पठामः, संस्कृतं लिखामः। एकवाक्यं न वयं संस्कृतविषये भाषणं कुर्मः, किन्तु भाषणं कुर्मः।